आरम्भं कुर्मः। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च नतोऽस्मि मुनित्रयम्। सूत्रार्हं चिन्तये पुण्यं महर्षिणः स्तूयमानोक्तम् यदा अस्माकं सूत्रमिदानीं चलति, अरे एतत् सूत्रमस्ति सम्प्रचानुराधा इति अनिरुद्धः इति सूत्रं चलति। तत्र सूत्रसङ्ख्या वयं ह्यः कानिचन उदाहरणानि अपि दृष्टवन्तः। मिलन क्या? एक सेकंड। इदानीं सूत्रं दृश्यते भवतां पुरतः। अस्तु। इति सूत्रं तत्र वयम् एतेभ्यः सम उपसर्गपूर्वक पृच्छ तस्य विषये वयं चर्चां कृतवन्तः। तदनन्तरं पुनः द्वितीयमस्ति अनुरोधी इति तत्र चर्चां कृतवन्तः, घिनुन् प्रत्ययविधायकं सूत्रं। तर्हि तृतीयमस्ति आङ् उपसर्गपूर्वक यमु धातु। यमु धातु तत्र आयमि आयामी इति रूपं भवति। आयामी इति रूपं भवति। यः प्रयासं यः विस्तारं करोति तादृश स्वभाववान् इति। आ उपसर्गपूर्वक यम धातोः विस्तारार्थः अस्ति आयामः इत्यादिकं। तर्हि तत्र आङ् उपसर्गपूर्वक यम धातु यमु उपरमे इति धातु अस्ति। यमु धातु उपरमार्थक यमु धातु। तस्मात् एतत् रूपं भवति। सर्वरूपाणि वक्तव्यानि इति न पश्यामि अहं, केवलं धातुपरिचयं कृत्वा वयं गच्छामः। यम उपरमे इति धातु अस्ति भुवादिगणे। तत्र यच्छति यच्छतः यच्छन्ति इति तत्र रूपं भवति। तत्र किं यमधातोः आ उपसर्गपूर्वक यमधातु इन आयमिन् इति रूपं भवति। तत्र सिद्धरूपं तु सरलमस्ति। एकक्षणं किञ्चित् एकक्षणं तिष्ठतु। आ उपसर्गपूर्वक यमधातु यमधातोः घिनुन् प्रत्ययः भवति चेत् तस्य किं भवति? तस्य पुनः कः इन आयम इन इति भवति। आयम इन इति भवति चेत् तत्र एकक्षणं
मम किञ्चित् कंप्यूटर् आ इति भवति यम धातु यम इति धातु भवति यम धातु भवति तस्मात् घिनुन् प्रत्ययः इन इति भवति तत्र किं भवति आ यम इन् इति स्थिते तत्र उपधा दीर्घः भवति अतो उपधायाः इति तेन किं भवति आ याम इन् इति भवति इन् इति भवति एवं आयामिन् इति प्रातिपदिकं भवति आयामिन् इति प्रातिपदिकं भवति आयामिन् इति प्रातिपदिके सुप्रत्यये स्वादिकार्ये आया तत्र स्वादिकार्ये तत्र किं भवति आयामी इति रूपं भवति आयामी इति रूपं भवति तत्र आयामी इति शब्दः भवति तत्र एवमेव अन्यशब्दाः द्रष्टव्याः केवलं द्वितीय अग्रशब्दः आयासी इति शब्दः आयासी इति शब्दः आयासी इति शब्दस्य कथं भवति आयासी इति शब्दस्य तत्र कः धातुः भवति यसु प्रयत्ने इति धातुः यसु प्रयत्ने या यसु यसु प्रयत्ने इति दिवादिगणपठित धातुः आ उप यस्यति इति रूपमस्ति यसति इति रूपमस्ति यस्यति यसति इति यस्यति यस्यतः इति अनन्तरं यसति यसतः इति रूपद्वयं तत्र तत्र आ उपसर्गपूर्वक यस् धातु आयस् इन् आयसिन् आयासिन् इति रूपं भवति यथा पूर्वम् अत्रापि एवमेवं भवति तद् दर्शनीयं नास्ति भवन्तः कर्तुं शक्नुवन्ति आ उपसर्गपूर्वक यस् इन् उपधावृद्धि अथवा उपधायाः इति आयासिन् इति प्रातिपदिकं भवति अपरं प्रातिपदिकमस्ति संसर्गी इति प्रातिपदिकं यः सृजनं करोति यः संसर्गं करोति तादृश स्वभाववान् इत्यर्थे सम उपसर्गपूर्वक सृज धातु धातुः अस्ति सृज धातु भवति सृज विसर्गे इति दिवादिगणपठित धातु सृज्यते सृज्येते सृज्यन्ते सृज्यसे सृज्येते सृज्यद्वे सृज्ये सृज्यावहे सृज्यामहे इति अस्ति तर्हि सृज धातोः तत्र किं भवति तत्र सम उपसर्गपूर्वक सृज धातु अस्ति संसर्गी यः संसर्गं करोति तादृश स्वभाववान् इत्यर्थः तत्र सम इति उपसर्गः सम उपसर्गः तदनन्तरं कः धातुः सृज धातुः तदनन्तरं घिनुन् प्रत्ययः अनुबन्धलोपे इन् एतेन सूत्रेण किं सम्पृचानुरुथ इति सूत्रेण तदनन्तरं पुनः धातोः ऋकारस्य तत्र किं भवति अचोनिति इति वृद्धि भवति तत्र किं तस्य पूर्वमेकम् आसीत् खलु तदहं न दृष्टवान् एतत् समापयामः क्षम्यताम् तत्र घिनुनिति तदनन्तरं लघुपथगुणः भवति अत्र पुगन्धलघुपथस्य इति गुणः भवति पुगन्धलघुपथस्य इति गुणे सा म सर्ज इति भवति गुणे सर्ज इति भवति इन इति भवति एवं प्रक्रिया भवति तदनन्तरं किम् अग्रे भवति समसृज इन इति अभवत् तदनन्तरं चचोः कुघिण्यतोः इति सूत्रेण तत्र जकारस्य कुत्वं भवति चेत् गकारः भवति तर्हि सा म सर्ग इति भवति इन् भवति राइट तर्हि मिलित्वा इदानीं तत्र एतत् सर्वं भवति किं भवति सम सर्ग इन् मकारस्य तत्र एतत् भवति खलु किं भवति अनुस्वारः भवति मूनुस्वारः इति अनुस्वारः भवति
तर्हि तत्र किं रूपं भवति संसर्ग इति भवति इति प्रातिपदिकं संसर्ग इति भवति संसर्गिन् इति प्रातिपदिकं भवति संसर्गिन् इति प्रातिपदिकं भवति संसर्गिन् इति प्रातिपदिकात् सुप्रत्यये तदनन्तरं स्वादिकार्ये तत्र किं भवति संसर्गिन् इति भवति संसर्गिन् इति संसर्गिन् इति रूपं भवति तत्र तदनन्तरं किं भवति अग्रे संसर्गी इति तत्र एकं रूपं मया किञ्चित् स्किप् अभवत् तत् किमस्ति तत्र परिसारी इति एकं रूपमस्ति परिसारी इति परिसारी इत्युक्ते यः सर्वत्र गच्छति सः तादृशः सृगतौ इति धातु सृगतौ इति धातु परि परि उपसर्गपूर्वक सृ धातु सृगतौ एतद् भुवादिगणे अस्ति सरति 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 सरतः सरति इति तत्र एवमस्ति सर धातोः धावति इत्यपि रूपं भवति कारण सरति इत्यस्य वेगेन गच्छति अस्मिन् अर्थे यदि अयं धातुः प्रयुज्यते तर्हि सार्वधातुकलकारेषु अस्य धाव इति आदेशः भवति इति अस्ति सार्वधातुकलकारेषु तर्हि धावति इति सरति इति धावति पश्यतु सर्वत्र सार्वधातुकलकारेषु एवं भवति धावतु इति दृश्यते अधावत् इति दृश्यते धावेत् इति दृश्यते यदा विधिलिङ् अनन्तरं लङ्लकारः अनन्तरं लोट् लकारः अनन्तरं लट् लकारः एतेषु लकारेषु किं दृश्यते तत्र धाव इति आदेशः भवति तेन सरति इत्यपि रूपं भवति तस्यैव धावति इत्यपि रूपं भवति वेगेन गच्छति इत्यर्थे धावति इति वदति तर्हि अत्र किमस्ति अग्रे परि इति उपसर्गः परि उपसर्गपूर्वक सृ धातु अनन्तरम् इन् परि उपसर्गपूर्वक सृ धातु अनन्तरम् इन् भवति तर्हि सृ इत्यस्य किं भवति अत्र अचोजनिति इति सूत्रेण तत्र वृद्धिः भवति तर्हि किं भवति परि सा परिसार इति भवति खलु परिसार इन् इति भवति तर्हि मिलित्वा परिसारि परिसारिन् परिसारिन् इति प्रातिपदिकं भवति परिसारिन् इति प्रातिपदिकं भवति तर्हि तत्र एवं तस्मात् पुनः सुप्रत्यये परिसारी इति तत्र किं भवति रूपं भवति परिसारी इति परि एवं एवं तस्य प्रथम एकवचनं परिसारी परिसारिणौ परिसारिणः इति सिद्धरूपं भवति यथा परितः भ्रमणं करोति परितः गच्छति इत्याद्यर्थे सर्वत्र गच्छति इत्यर्थे परिसारी इति रूपं भवति तर्हि एतद् अभवत् तर्हि अनुरोधी आयामी आयासी परिसारी संसर्गी तदनन्तरं परिदेवी इति शब्दः परिदेवी परिदेविनौ परिदेविनः इति सिद्धरूपं परिदेविनः यः परिदेवनं करोति इत्युक्ते सर्वत्र शोकं करोति सः सर्वत्र तादृशः कश्चन सर्वत्र शोकभावं दर्शयति तादृशः अस्ति परिदेवी इति तत्र परिपूर्वक तत्र धातु अस्ति देव्र धातु देव्र इति धातु अस्ति देव्र धातु देव्र देवने इति धातु अस्ति देवते देवेते देवन्ते परि इति उपसर्गः भवति तर्हि परिदेवते परिदेवनं करोति इत्यर्थ परिदेवते तत्र देवसे देवेथे देवद्वे देवे देवावहे देवामहे इति आत्मनेपदी भुवादि अकर्मक धातु सेट् अस्ति देव्र इति देवने इति अत्रापि एवमेवं भवति परि उपसर्गपूर्वक किं भवति देव धातु परि उपसर्गपूर्वक देव धातु
तर्हि किं भवति अत्र किमपि नास्ति परि उपसर्गपूर्वक देव धातु भवति चेत् परि देव इन् किं भवति परिदेविन् गिनुन् प्रत्ययान्तः परिदेविन् इति भवति परिदेविन् इति भवति परिदेविन् इति सुप्रत्यये तस्य स्वादिकार्ये परिदेवी इति रूपं भवति परिदेवी परिदेविनौ परिदेविनः इति अग्रिमं रूपमस्ति सञ्चारी इति रूपं सञ्चारी सञ्चारी इति चर् ऐ क्षम्यता सञ्चारी न किमस्ति एतत् क्षणं संज्वरी इति अस्ति खलु क्षम्यता सञ्ज्वारी सञ्ज्वारी इति सञ्ज्वारी इति ज्वरः यस्य ज्वरः अस्ति सर्वदा यदा सर्वदा रोगनिर्माणं करोति सः सः सञ्ज्वारी इति अस्ति अर्थात् सम्यक् यदि सः सम उपसर्गपूर्वक ज्वरधातु अस्ति ज्वरधातु रोगे अस्ति रोगार्थे ज्वर इति धातु अस्ति ज्वर इति अस्ति पश्यतु ज्वररोगे इति धातु अस्ति ज्वररोगे ज्वरति ज्वरतः ज्वरन्ति ज्वरसि ज्वरथः ज्वरथा ज्वरामि ज्वरावः ज्वरामः इति तत्र ज्वररोगे इति अस्ति तर्हि अत्र किं भवति इति पश्यामः वयं सम् इति उपसर्गपूर्वकः ज्वरधातु तदनन्तरं पुनः गिनुन् प्रत्ययः तत्र पुनः किं भवति ज्वर अस्ति खलु ज्वर इति अस्ति तत्र ज्वर इति अस्ति तर्हि किं भवति अग्रे ज्वार इति भवति खलु कथं भवति प्रक्रिया सम उपसर्गपूर्वक ज्वर ज्व अध उपधायाः भवति खलु इन् अध उपधायाः इति भवति तर्हि तत्र किं भवति संज्वार सम अनन्तरं ज्वा इति भवति इन् भवति मिलित्वा संज्वारिन् इति भवति संज्वारिन् इति प्रातिपदिकं भवति एवं संज्वारिन् इति भवति तदनन्तरं तत्र एतदस्ति खलु अनुस्वारस्य इ परसवर्णः इति सूत्रेण तत्र किं भवति तत्र किं भवति अनुस्वारः अभवत् अनुस्वारस्य यै परसवर्णः एतत् सर्वं कामन् अस्ति इति कृत्वा अहं तस्मिन् अधिकं न उक्तवान् सम् एवं भवति एवं संज्वारिन् इति भवति संज्वारिन् संज्वारिन् इति भवति रैट् सुप्रत्ययत्वे विसर्गे तत्र क्षम्यता सुप्रत्यये तस्य पुनः लोपे अन्यस्वातिकार्ये उपधा दीर्घे इत्यादिकं भूत्वा संज्वारिन् इति तत्र इति रूपं भवति संज्वारी संज्वारिणौ संज्वारिणः इति सिद्धरूपं भवति परिक्षेपी इति अग्रिमं रूपं परिक्षेपी परिक्षेपी इति परि उपसर्गपूर्वक क्षिप प्रेरणे इतः पूर्वम् अस्माभिः दृष्टधातुः अस्ति परि उपसर्गपूर्वक क्षिप धातु परि क्षिप इन् परिक्षिभिन् परिक्षिभिन् तत्र गुणः परिक्षेपी लघुपथगुणः क्षिप इति भवति तत्र लघुपथगुणः पुगन्धलघुपथस्य इति परिक्षेप इन् परिक्षेपिन् इति भवति दर्शनीयं नास्ति खलु भवन्तः जानन्ति खलु क्षिप क्षेपु भवति तावदेव पुगन्धलघुपथस्य इति गुणः अग्रिममस्ति परिराटी इति अस्ति
अत्र एक नवीनधातुः अस्ति रट धातु। वयं जानीमः, शब्दं वयं जानीमः, परन्तु यदा धातु किञ्चित् एवमस्ति। रट धातुः अस्ति, रट परिभाषणे इति धातुः अस्ति। पश्यतु, रटति रटति इति वयं जानीमः, शब्दं वयं जानीमः, रटति रटतः रटन्ति, रटसि रटथः रटत, रटामि रटावः रटामः इति रट परिभाषणे इति धातु। परि उपसर्गपूर्वक रट धातु, परि उपसर्गपूर्वक रट धातु अस्ति। तत्र परि उपसर्गपूर्वक रट धातोः तत्र किं भवति? परि अनन्तरं रट, परि रट इति अस्ति धातु, अनन्तरं इन् घिनुन् प्रत्ययः, परि रट इति किं भवति? अत्र उपधा, उपधा वृद्धि भवति। परि परि वृद्धिः, परि राट, परिराट इन् एवं परिराटिन् इति प्रातिपदिकं भवति। परिराटिन् परिराटिन् इति प्रातिपदिकं भवति। तस्मात् सुप्रत्यये परिराटी इति शब्दः। परिराटी इत्युक्ते यः बहु अटनं करोति, रटनं करोति, अटनं न रटनं करोति, परिभाषणं करोति, बहु वदति, तादृशः अस्ति परिराटी इति। परिराटी इति अत्र अधिकं यदा अधिकं भाषणं करोति, भाषणमिति न वक्तुं शक्यते, बडबड करोति इति वयं वदामः खलु, सः परिराटी अस्ति। वदति चेत् परिवादी भवति। यदा किञ्चित् अर्थपूर्वकं वदति, सीरियस्लि वदति, किञ्चित् अधिकं वदति, सः परिवादी भवति। तदस्ति अग्रे परिवादी अस्ति। परन्तु यः विनाकारणं किमपि जल्पनं करोति, सः परिराटी अस्ति। एतयोः द्वयोः मध्ये महान् भेदः अस्ति। यदा अन्यथा अहमपि प्रातःकाले एकघण्टां वदामि इति कृत्वा परिराटी भवेयं, तन् मा भवतु इति कृत्वा अहं तु परिवादी अस्मि इति अस्ति। तर्हि परिवादी इति शब्दः अस्ति, अग्रिमः शब्दः। तत्र एवं समानमेव भवति। तत्र परीक्षपि अभवत्, परिराटी अभवत्, परिवादी। परिवादी इत्युक्ते वयं जानीमः वद व्यक्तायां वाचि, वद धातु वद व्यक्तायां वाचि इति धातु। परि उपसर्गपूर्वक वद धातु घिनुन् प्रत्ययः, परि वद इन्, अथ उपधायाः इति उपधा वृद्धि, परि वाद इन् परिवादिन् इति शब्दः। तस्मात् सुप्रत्यये परिवादी। परिदाही इति शब्दः। परि उपसर्गपूर्वक दह धातु, दह धातु अस्ति। दह धातोः अर्थः कः? दह भस्मीकरणे इति अस्ति। दह भस्मीकरणे इति धातु। दह भस्मीकरणे शब्दं वयं जानीमः। एकक्षणम्। दह भस्मीकरणे इति भुवादिगणपठितधातुः। दहति दहतः दहन्ति, दहसि दहथः दहथ, दहामि दहावः दहामः। दह दह इति धातु। परि उपसर्गपूर्वक दह धातु, परि उपसर्गपूर्वक एवमेव परि दह इन्, परि अधो उपधायाः इति दीर्घः, परि दाह इन् परिदाहिन् इति प्रातिपदिकं। सुप्रत्यये स्वादिकार्ये परिदाही इति रूपं भवति। परिदाही इति भवति। अग्रिममस्ति परि, किमस्ति? परिवादी अभवत्, परिदाही अभवत्, परिमोही इति शब्दः। परिमोही इति शब्दः कथं भवति?
परिमोही इति अथवा महान् मोहः अस्ति यस्य महान् मोहः अस्ति सः अस्ति परिमोही इति बहु अधिकं मोहः यस्य अस्ति सः परिमोही इति अस्ति मुह मुह वैचित्ये इति धातु मुह धातु पश्यतु धातुं दर्शयामि मुह धातु मुह वैचित्ये इति धातु अस्ति पश्यतु टू लॉस सेंसेस मोहम टू फेंट टू बी फूलिश टू इर इत्यादिषु अर्थेषु मुह धातोः प्रयोगः भवति मुह्यति तथा देहान्तर प्राप्तिर्धीरस्तत्र न मुह्यति इति अस्ति तत्र नयनां प्राप्य विमुह्यति भगवद्गीतायां बहुत्र सन्ति नैते श्रुति पार्थ ज्ञानं योगी मुह्यति कश्चन इति अज्ञानेन आवृतं ज्ञानं तेन मुह्यन्ति जन्तवः इति अस्तु मुह मुह धातु परि इति अस्ति परि अनन्तरं मुह अनन्तरं इन् परि मुह इन् परिमुह इन् इति स्थिते तत्र किं भवति पुगन्तलघुपथस्य इति गुणः भवति चेत् परि मोह इन् इति भवति परिमोहिन् इति शब्दः भवति परिमोहिन् तत्र पुनः सुप्रत्यय स्वादिकार्ये परिमोही इति शब्दः एतावत् पर्यन्तं शब्दानुक्तः इदानीं किञ्चित् विना उपसर्गशब्दाः अपरः एकः शब्दः अस्ति दोषी इति शब्दः दोषी दोषयुक्त स्वभाववान् इत्यर्थे दोषी सः दोषी अस्ति इत्यादि प्रयोगं वयं कुर्मः तत्र किम् अस्ति कः धातुः अस्ति तत्र दुषवैकृत्ये इति धातु कथम् अस्ति दुष दुष धातु दुषवैकृत्ये इति धातु अस्ति दुषवैकृत्ये इति धातु दुष्यति दुषवैकृत्ये इति धातु तस्मिन् तत्र दुषवैकृत्ये इति धातोः तत्र किं भवति दुषवैकृत्ये इति अस्ति तस्मात् धातु दुष इति धातु दुष धातु भवति दुष धातु भवति रूपं सरलमस्ति दुष धातु दुष धातोः दु ष इति धातु दुष धातु घिनुन् प्रत्ययः दुष इन इति भवति दुष इन इति भवति चेत् पुगन्तलघुपथस्य इति सूत्रेण तत्र किं भवति तत्र पुगन्तलघुपथस्य इति गुणः भवति दोष इन् भवति दोषिन् इति भवति अनन्तरं स्वादिकार्ये दोषी दोषी दोषिणौ दोषिणः इति सिद्धरूपं दोषी दोषिणौ दोषिणः इति तत्र सिद्धरूपं भवति अनन्तरम् अग्रे द्वेषी इति शब्दः अस्ति द्वेषी द्वेषी इति शब्दः एतत् किं भवति दोषी अभवत् द्वेषी तत्र कः धातुः अस्ति द्विष अप्रीतौ इति धातु कः धातुः द्विष अप्रीतौ इति धातु द्विष द्वेष्टि दुष्टः दुषन्ति इति एकं रूपं दुष्टे दुषाते इति दुषते इति अग्रिमं रूपम् इति परस्मैपदी आत्मनेपदी च द्वेष्टि दुष्टः दुषन्ति द्वेक्षि दुष्टः द्विष्ठ द्वेष्मि द्विष्वः द्विष्मः इति आत्मनेपदी दुष्टे द्विषाते दुषते द्विक्षे द्विषाधे द्विड्वे द्विषे द्विष्वहे द्विष्महे इति तत्र सिद्धरूपं भवति एतत् सर्वं पठनीयं तत् सर्वम् अवश्यं सर्वैः ज्ञातव्यम् इति अस्ति तत्र किमस्ति एवमेवं भवति द्विषि द्विष द्विष धातु द्विष धातु अस्ति एवमेव द्विष धातोः इन् तदनन्तरं पुगन्तलघुपथस्य इति गुणः तत्र
पुगन्तलघुपथगुणे द्वेष द्वेष इति भवति द्वेष इन् अभवत् द्वेषिन् इति शब्दः द्वेषिन् इति भवति द्वेषिन् इति प्रातिपदिकं भवति तस्मात् स्वादिकार्ये द्वेषी इति शब्दः एवमेव द्रोही द्रोही इत्युक्ते तुष्टिद्रोहं करोति यः तादृशस्वभाववान् इत्यर्थः द्रोही तत्र द्रुह जिघांसायाम् इति धातु कः धातुः द्रुह जिघांसायाम् इति धातुः अस्ति पश्यतु दिवादिगणे अस्ति द्रुह्यति द्रुह्यति द्रुह्यतः द्रुह्यन्ति इति रूपं द्रुह धातु द्रुह जिघांसायाम् इति धातु तस्मात् द्रोही इति शब्दः द्रुह पुगन्तलघुपथस्य इति गुणः द्रोह इन् द्रोहिन् योगी इति शब्दः योगसाधना यस्य स्वभावः अस्ति सः योगी योगसाधना यस्य स्वभावः अस्ति सः योगी धातुः कः तत्र धातुद्वयमस्ति किं किम् अस्ति युजिर योगे इति धातुः अस्ति युज समाधौ इति धातुः अस्ति इति उभयतः अपि योगी इति शब्दः निष्पद्यते तत्र युज धातोः पश्यतु उभयतः अपि अस्ति युज पश्यतु युज समाधौ इति दिवादिगणे अस्ति युजिर योगे इति रुधादिगणे अस्ति अनन्तरं युज संयमने इति चुरादिगणे अपि अस्ति एतत् पश्यतु युङ्क्ते युनक्ति युङ्क्तः युङ्क्ति युङ्क्ते युञ्जाते इति एतत् अस्माभिः पूर्वं दृष्टमस्ति तद् एकमस्ति तदनन्तरम् अपरधातुः अस्ति एतत् युज समाधौ तत्र युज्यते इति अस्ति इति रूपद्वयं युङ्क्ते अथवा युनक्ति इति एकं रूपम् अनन्तरं युज्यते युज्यते युज्यन्ते इति अपरमस्ति तर्हि एतस्मात् योगी इति शब्दः निष्पद्यते युज धातोः इन् प्रत्ययः किं भवति पुगन्तलघुपदस्य इति गुणः भवति चेत् योज इति भवति इन् भवति अनन्तरं किं भवति चचोः पुगण्यतोः इति सूत्रेण तत्र किं भवति कुत्वं भवति इन् भवति योगी इति भवति मिलित्वा योगिन् इति प्रातिपदिकं स्वादिकार्ये योगी इति शब्दः आक्रीडी इति कश्चन शब्दः आक्रीडी इत्युक्ते सर्वदा क्रीडति सः तादृशः आक्रीडी बहु क्रीडति इति बहु अधिककालं क्रीडति इति सः किं भवति सः तादृशः अस्ति तत्र आक्रीडी इति आ उपसर्गपूर्वक क्रीडधातु क्रीड विहारे क्रीडधातु विहारे क्रीड क्रीड इति अस्ति खलु एतदस्ति पश्यतु क्रीडविहारे क्रीडति क्रीडतः क्रीडन्ति इति शब्दं भवन्तः जानन्ति क्रीडति क्रीडतः क्रीडन्ति इति क्रीडविहारे इति धातुः अस्ति क्रीडति तर्हि आ उपसर्गपूर्वक क्रीड धातु आक्रीड इन् आक्रीडिन् इति रूपं भवति आक्रीड इन् आक्रीडिन् इति अग्रे विवेकी इति शब्दः विवेकी इति कः धातुः अस्ति वि उपसर्गपूर्वक विचिर पृथक् भावे इति धातुः कः धातुः विचिर पृथक् भावे इति धातुः ज्ञानति रूपं भवति विनक्ति विनक्ति विङ्क्तः विञ्चन्ति उभयपदी अस्ति विनक्षि विङ्क्तः विङ्क्थ विनच्मि विञ्च्वः विञ्च्मः विङ्क्ते विञ्चादे विञ्चते इति तत्र अपरं टू डिवाइड टू सेपरेट टू रिमूव परन्तु उपसर्गयोगः भवति तत्र
उपसर्गयोगः भवति चेत् तत्र यः विवेचनं करोति, विवेकः यस्य विवेकस्वभावी इत्यर्थे विवेकी इति शब्दस्य अर्थं तु भवन्तः जानन्ति। विवेकी इति शब्दस्य अर्थं तु जानन्ति। तर्हि तत्र किं भवति? विच इति भवति लघुपदगुणः पुगन्धलघुपदस्य। किं किं भवति? वि उपसर्गपूर्वक कः धातुः? विच धातुः इन्। पुगन्धलघुपदस्य इति गुणः, तर्हि किं भवति? वि वेच इन्। तदनन्तरं चजोः कुघिण्यतोः इति सूत्रेण तत्र किं भवति? कुत्वं भवति। तर्हि विवेकिन् इति प्रातिपदिकं विवेकी। त्यागी इति शब्दः, त्यागी इति शब्दस्य किं भवति? धातुः त्यज धातु। त्यजहानौ इति धातुः। त्यजहानौ इति धातोः त्यज इन्न अद उपधायाः इति उपधावृद्धि त्याज इन्न, चजोः कुघिण्यतोः इति कुत्वं त्याग इन्न त्यागिन् इति शब्दः। रागी इति शब्दः, यत्र रागः अस्ति यस्य सः रागी इति। रञ्ज धातु, रञ्ज रागे। पश्यतु, रञ्जरागे इति धातुः अस्ति। रञ्जरागे इति भवति चेत् रजति रचतः रजन्ति, रजसि रजतः धातुद्वयमस्ति रञ्ज, रञ्जति इत्यपि रूपं भवति। तर्हि अत्र किं भवति? रञ्ज धातु, रञ्ज गिनुन्। अत्र नकारलोपः निपातितः अस्ति। अत्र रजति इति अस्ति खलु रूपं। तर्हि अत्र अयं धातुः इति नास्ति, अपि तु अस्मिन् धातोः औपदेशिकावस्थायामेव नकारः विद्यते। अस्य नकारस्य अग्रे परसवर्णेन ञकारादेशः विद्यते। अन्तिमरूपेषु सर्वत्र ञकारः एव श्रूयते, नहि न। अतः अत्र अन्वेषणसौलभ्यार्थं मूलरूपे अपि ञकारः एव निर्दिष्टः इति उक्तम्। तर्हि रजति इति शब्दः, तत्र किं भवति? नकारलोपः निपातितः अस्ति। तर्हि किं किं भवति इति एकवारं पश्यामः। धातु किमस्ति? रञ्ज। एवमस्ति, रञ्ज इति नकारः अस्ति वस्तुतः, अनन्तरम् इन्, तत्र नकारस्य लोपः निपातितः। तर्हि किं भवति? रज इति भवति, इन् भवति। तदनन्तरम् अग्रे तत्र उपधावृद्धि भवति चेत् राज इन् इति भवति। कुत्वं चचोः कुघिण्यतोः, तर्हि रागिन् इति शब्दः। रागिन् इति शब्दः भवति। रागिन् इति, रागी इति शब्दः भवति। एवमेवं भागी इति शब्दः, यः भागी इति, यः सेवनं करोति, सेवां करोति, तादृशः अस्ति भागी इति शब्दः। भज सेवायाम् इति धातोः निष्पन्नः शब्दः। भज सेवायाम्, एवमेव समानं भज इन्न उपधादीर्घः भाज इन्न कुत्वं भाग इन्न भागिन् इति शब्दः। अतिचारी इति शब्दः अग्रिमः शब्दः। तर्हि इदानीम्
अन्तिम समाप्ति अतिचारी इति तावत् एतावत् पर्यन्तम् अभवत्। इदानीं द्वित्रिशब्दाः सन्ति। अतिचारी इति यः अधिकं चरति, यदि आवश्यकतां विहाय आवश्यकता अपेक्षया अपि अधिकं यः चरति सः कः भवति? अतिचारी इति भवति। अतिचारी अतिचारी इति शब्दः। अतिचारी इति अस्ति। तत्र किमस्ति? अति उपसर्गपूर्वक चर् धातु, चर् गतिभक्षणयोः पूर्वं दृष्टम् अस्माभिः, दृष्टः धातुः चर् गति अति अनन्तरं चर् इन् अतिचरिन् उभधा वृद्धिः भवति चेत् अतिचारिन् अति चर प्रक्रिया नावश्यकी। अतिचारी अतिचारिणौ अतिचारिणः। अपचारी यः अपचारं करोति अपराधं करोति तादृश स्वभाववान् इत्यर्थे अप उपसर्गपूर्वक चर् धातोः इन् अपचारिन् इति घिनुन्। आमोषी इति शब्दः। आमोषी इत्युक्ते कः? चोरः। आमोषी इत्युक्ते चोरः। मुष धातु, मुष मुष स्तेये इति धातुः अस्ति। मुष स्तेये इति धातुः अस्ति। तस्मात् क्रियादिगणे अस्ति मुषस्थेये इति धातु। मुष्णाति मुष्णीतः मुष्णन्ति मुष्णासि मुष्णीथः मुष्णीथ मुष्णामि मुष्णीवः मुष्णीमः इति सिद्धरूपम्। तत्र आ उपसर्गपूर्वक मुष धातु। आ उपसर्गपूर्वक मुष इति धातु। तत्र इन् आमोषिन् इति भवति। उपधा तत्र गुणः भवति, लघुपधगुणः। तर्हि आ मो षि न आमोषिन् इति प्रातिपदिकम्। आमोषिन् इति प्रातिपदिके तत्र किं भवति? आमोषि तत्र आमोषि इति भवति। अन्यस्वादिकार्ये आमोषिन् इति भवति। तत्र अन्तिमं रूपमस्ति अभ्याघादी इति शब्दः। अभ्याघादी इति अभि उपसर्ग अभि आ उपसर्गपूर्वक हन धातु। हन धातु अनहिंसागत्योः। तत्र उपसर्गद्वयं किं किम् अस्ति? उपसर्गद्वयं किं किम् अस्ति? अभि अभि आङ् आ आङ् आ इत्येवं पश्यामः। अनन्तरं कः धातुः? हन धातु। अनहिंसागत्योः। किं किं भवति? हनहिंसागत्योः इति धातु। इन् इन् प्रत्ययः, किनुन् प्रत्ययः, किनुन् प्रत्ययः। तर्हि अग्रे किं किं भवति? अत्र उभधा वृद्धिः भवति। अभि अभि आ हा आन् इन् इन् राइट। अग्रे तत्र कुत्वं भवति। कारस्य हो हन्तेर्निणिन्नेषु इति कुत्वं भवति। तर्हि अहम् इदानीम् अभि प्लस् आ यणादेशं कृत्वा तद् एवं कृतवान्। अभ्या अत्र किं भवति? कुत्वं भवति चेत् भा न इन् इति भवति। इन् इति भवति। तर्हि धातोः तत्र किं भवति? कुत्वं भवति। तत्र किम् अनन्तरं किं भवति? तकारादेशः भवति खलु। धातोः किं भवति? अरे किं सूत्रमस्ति? खातिन् इति भवति खलु।
हनस्तो चिन्नलोः इत्यनेन तकारः हनस्तो हनस्तो चिन्नलोः चिन्नलोः हनः तकारादेशः भवति नीति नीति प्रत्यये परतः सति हनस्तो अचिन्नलोः इति सूत्रम् हनस्तो अचिन्नलोः इति सूत्रेण तत्र किं भवति तत्र तकारस्य नकारस्य तकारादेशः भवति तर्हि किं भवति अत्र एकक्षणम् भ्या खा तकारस्य अनेन सूत्रेण एतद् भवति किं भवति न तकारादेशः भवति तकार सूत्रं तु मया उक्तं किं सूत्रमस्ति हनस्तो अचिन्नलोः इति सूत्रेण तत्र एतद् भवति इन् मिलित्वा किं भवति सर्वं मिलित्वा अभ्याखाति अभ्याकातिन् इति प्रातिपदिकं भवति तस्मात् पुनः किं भवति स्वादिकार्ये अभ्याघादी इति भवति इति एतद् दीर्घं सूत्रमस्ति बहु दीर्घं सूत्रमस्ति दीर्घं सूत्रं भवन्तः अपि एतत् सूत्रं पठितुं प्रयत्नं कुर्वन्तु तावदेव अस्ति अग्रिमविषयं प्रति गच्छामः वयम् इदानीं वौ कष लस कत्थ सम्भः इति अस्ति पश्यतु वौ कष लस कत्थ सम्भः इति तत्र एवं सूत्रं तत्र घिनुन् प्रत्यय विधायकं सूत्रं घिनुन् प्रत्ययः एव अनुवर्तते घिनुन् अनुवर्तते कृत् इति अनुवर्तते शमित्यष्टाभ्यो घिनुन् इति सूत्रात् घिनुन् इति अनुवर्तते कृत् इति च प्रत्ययः परश्च आद्युदात्तश्च धातोः वर्तमाने इति एतत् सर्वं यथा पूर्वं तत्र भवति तत्र धातु चतुष्टयं निर्दिष्टम् अस्ति किं किमस्ति कष धातु कष हिंसार्थः लस श्लेषणक्रीडनयोः कत्थ श्लाघायां स्रम्भु विश्वासे इति एतेभ्यः धातुभ्यः विशब्दे उपपदे खिनुन् प्रत्ययः भवति इति तच्छील तद्धर्म तत्साधुकारिषु अर्थेषु कर्तरि द्योत्ये वि पूर्वक कष लस कत्थ अनन्तरं श्रम्भ धातुभ्यः घिनुन् प्रत्ययः स्यात् इत्यर्थः घिनुन् प्रत्ययः स्यात् इत्यर्थः सिद्धान्तकौमुद्यां विशेषतया किमपि दत्तं नास्ति वौ इति अत्र बालमनोरमायामपि किमपि नास्ति अर्थः स्पष्टमस्ति सूत्रार्थः स्पष्टः तेन कारणेन विशेषविवरणं नास्ति विकाशी विलासी विकल्थी विस्रम्भी इति उदाहरणद्वयं तस्य कृते एवं उदाहरणद्वयम् कषधातु कषधातु अस्ति वि उपसर्गपूर्वक कषधातु तत्र एवं भवति वि पूर्वक कष हिंसार्थः कः धातु कष कषहिंसायाम् इति अस्ति धातु कषहिंसायाम् इति धातोः तत्र किं भवति कषति कषतः कषन्ति कषसि कषथः कषथ कषामि कषावः कषामः इति सिद्धरूपं तत्र तर्हि किं भवति वि इति अस्ति खलु वि अनन्तरं कष
कष इति अस्ति वि कष इति अस्ति वि कष इति स्थिते वि कष इति स्थिते किं किं भवति अत्र अतौ उपधायाः इति वृद्धिः भवति इन् अस्ति एव किनुन् प्रत्ययः अनेन सूत्रेण वि कषि का का इति भवति काशिन् काषि काशिन् एवमेव मिलित्वा एव करोमि अहं काशि एवं भवति विकाशिन् इति भवति अतः उपधायाः इति विकाशिन् इति भवति विकाशिन् इति भवति चेत् तत्र स्वादिकार्ये विकाशी विकाशिनौ विकाशिनः इति सिद्धरूपम् अर्थात् यः मारयति अथवा हिंसां करोति तादृशस्वभाववान् विकाशी इति तादृशस्वभाववान् हिंसा यस्य स्वभावः अस्ति सः विकाशी इति अस्ति विलासी लस श्लेषण क्रीडनयोः यदा किं वदामः यः अधिकं मस्ती करोति यः विलासं करोति अधिकं सः विलासी इति अस्ति वि उपसर्गपूर्वक कः धातु लस् धातु लस श्लेषण क्रीडनयोः इति धातु किं कः धातुः अस्ति लस इदानीं लस् इति शब्दः बहु प्रसिद्धः अस्ति लस् इति धातु किमर्थं कस्मिन् अर्थे एकक्षणम् एतदस्ति अरे धातुरेव न दृश्यते लस कस्मिन् अर्थे श्लेष पश्यतु लसति लसतः लसन्ति इति यदा विलसति लस श्लेषण क्रीडनयोः इति अर्थे लसति लसतः लसन्ति इति धातुः अस्ति वि अनन्तरं लस अतः उपधायाः इति वृद्धिः विलास विलास इन्न विलासिन् विकथि इति विकथि कथ श्लाघायां श्लाघनं करोति आत्मप्रशंसा यस्य स्वभावः अस्ति सः विकथि इति उच्यते विकथि विकथिन् इति प्रातिपदिकं विकथिन् वि उपसर्गपूर्वक कथ धातु कथ कथ श्लाघायाम् इति विकथनम् इत्यादि शब्दान् वयं जानीमः कः धातुः अस्ति क पश्यामः क अनन्तरं किमस्ति थ अनन्तरं पुनः थ कत्थश्लाघायाम् इति अस्ति कत्थते इति प्रयोगः कत्थ श्लाघायां कत्थते कथ्येते कथन्ते कत्थसे कथ्येते कथद्वे सः कथते इत्युक्ते सः बहु आत्मप्रशंसां करोति इत्यर्थः सः कथते इति सामान्यतः तस्मिन् अर्थे एव तस्य प्रयोगः तर्हि वि कथ इन्न विकथिन् वि कथ इन्न विकथिन् इति प्रयोगः तदनन्तरं विकथि इति विस्रम्भी इति शब्दः विस्रम्भी विस्रम्भी इत्युक्ते यः विश्वासं कर्तुं शक्नोति विपूर्वक स्रम्भु विश्वासे इति धातु स्रम्भु विश्वासे इति धातुः अस्ति तत्र एतदस्ति स्रम्भु इति दृश्येत तत्र विस्रम्भते
विस्रम्भेते विस्रम्भन्ते विस्रम्भसे विस्रम्भेते विस्रम्भद्वे इति तावदेव अस्ति। विस्रम्भ विस्रम्भिन् इति शब्दः भवति, विस्रम्भी इति अस्तु। तर्हि वौ कष एतत् अभवत्। इदानीम् अग्रिमसूत्रमस्ति, लघुसूत्रमस्ति अपेच लशः इति धातुः। अपेच लशः तत्र अप पूर्वक अपः अपे इति सप्तमी एकवचनं, च इति अव्ययं, लशः इति पंचमी एकवचनं। लश धातु लशकान्तौ इति धातु। अपपूर्वक लश धातोः घिनुन् प्रत्ययः भवति इति अस्ति। चकारग्रहणेन वि पूर्वक इत्यपि अस्ति। अपपूर्वक अपलाशी विलाशी इति रूपद्वयम्। अपपूर्वक लश धातोः तच्छील तद्धर्म तत्साधुकारिषु अर्थेषु किं भवति? तत्र कः प्रत्ययः भवति? घिनुन् प्रत्ययः भवति। तर्हि लश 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 धातु लशकान्तौ इति धातु अस्ति। लशकान्तौ इति लशति लश्यति इति रूपद्वयं। लशति लशतः लशन्ति इति। वि भवति चेदपि भवति। तर्हि अप इति अस्ति, तदनन्तरं किमस्ति? लश अप लश अपलश इन् इति भवति। अपलश इन् इति अस्ति। उपधावृद्धि अपलाशिन् इति भवति। अपलाशि न अपलाशिन्। तत्र पुनः स्वादिकार्ये अपलाशीन् अपलाशी इति अपलाशी अपलाशिनौ अपलाशिनः इति सिद्धरूपम्। एवमेवं विलाशी विलाशिनौ विलाशिनः इति वि भवति चेत् विलाशिन् इति भवति। विलाशिनौ इति रूपं भवति इति वयं तावदेव तत्र अपेच प्रे लप स्त्रद्रु माथा वद वसः इति सूत्रं वयं श्वः पश्यामः। तदपि घिनुन् प्रत्यय विधायकं सूत्रमस्ति। तदनन्तरं पुनः मुञ् प्रत्ययः भवति। एतावत् शान्तिमन्त्रेण कुर्मः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः।